सच्चिदानन्दरूपाय नमोऽस्तु परमात्मने ज्योतिर्मयस्वरूपाय विश्वमाङ्गल्यमूर्तये प्रकृतिः पञ्चभूतानि लोका स्वरास्तथा दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलम् रत्नाकराधौतपदाम् हिमालय किरीतिनीम् रत्ना वन्दे भारतमातरम् महेन्द्रो मलयः सह्यो देवतात्मा हिमालयः ध्येयो रैवतकोविन्ध्यो गिरिश्चारावलिस्तथा गंगा सरस्वती सिन्धुर्ब्रह्मपुत्रश्च गंडकी। कावेरी यमुना रेवा कृष्णा गोदा महानदी अयोध्या मथुरा माया काशी काञ्ची अवन्तिका वैशाली द्वारिकाध्येया पुरी तक्षशिलागया टलीपुत्रं विजयानगरं महत् इन्द्रप्रस्थं सोमनाथः तथा मृतसरः प्रियम् चतुर्वेदाः पुराणानि सर्वोपनिषदस्तथा रामायणं भारतञ्च गीता सद्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थस्सताङ्गिरः येष ज्ञाननिधिः श्रेष्ठः श्रद्धेयो हृदि सर्वदा अरुन्धत्यनसूया च सावित्री जानकी सती द्रौपदी कण्णगी गार्गी मीरा दुर्गावती तथा लक्ष्मी, रहल्या, चन्नम्मा रुद्रमाम्बा सुविक्रमा निवेदिता सारदा च प्रणम्या मातृदेवताः श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्च शुको बलिः दधीचि विश्वकर्माणौ पृथुवाल्मीकिभार्गवाः भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा शिबिश्चरन्ति देवश्च पुराणोद्गीतकीर्तयः बुद्धा जिनेन्द्रागोरक्षः पाणिनिश्च पतञ्जलिः शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ झूलेलालोथ चैतन्यस्तिरुवल्लुवरस्तथा नायन्मारालवाराश्च कम्बश्च बसवेश्वरः रविदासश्च कबीरो गुरुनानकः नरसिस्तुलसीदासो दशमेशो दृढव्रतः श्रीमच्छङ्करदेवश्च बन्धुसायणमाधवौ ज्ञानेश्वरस्तु कारामो रामदासः पुरन्दरः विरसा सहजानन्दो रामानन्दस्तथा महान् वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम् भरतर्षि कालिदासः श्रीभोजो जकणस्तथा सूरदासस्त्यागराजो रसखानश्च सत्कविः रविवर्माभातखण्डे भाग्यचन्द्रः स भूपतिः कलावन्तश्च विख्याताः स्मरणीया निरन्तरम् अगस्त्यः कम्बुकौण्डिन्यौ राजेन्द्रश्चोलवंशजः अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमशालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो बराबलः लाचिद्भास्करवर्मा च यशोधर्मा च हूणजित श्रीकृष्णदेवरायश्च ललितादित्य उद्बलः मुसनूरिनायकौ तौ प्रतापशिवभूपतिः रणजितसिंह इत्येते वीराविख्यातविक्रमाः वैज्ञानिकाश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो वराहमिहिरः सुधीः नागार्जुनो भरद्वाज आर्यभट्टो वसुर्बुधः ध्येयो वेङ्कटरामश्च विज्ञारामानुजादयः रामकृष्णो दयानन्दो रवीन्द्रो राममोहनः रामतीर्थोरविन्दश्च विवेकानन्द उद्देशाः दादाभाई गोपबन्धुः तिलको गान्धिरादृताः रमणो मालवीयश्च श्रीसुब्रह्मण्यभारती सुभाषः प्रणवानन्दः क्रान्तिवीरो विनायकः ठक्करो भीमरावश्च फुले नारायणो गुरुः सङ्घशक्तिप्रणेतारौ केशवो माधवस्तथा स्मरणीयाः सदैवैते नवचैतन्यदायकाः अनुक्ताये भक्ताः प्रभुचरणसंसक्तहृदयाः अविज्ञाता वीराः अधिसमरमुध्वस्तरिपवः समाजोद्धर्तारः सुहितकर विज्ञाननिपुणाः नमस्तेभ्यो भूयात् सकलसुजनेभ्यः प्रतिदिनम् इदमेकात्मता स्तोत्रम् श्रद्धया यः सदा पठेत् स राष्ट्रधर्मनिष्ठावान् अखण्डम् भारतम् स्मरेत् भारत माता की जय दृश पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्ति नो निर्वचनीयमेकम् यं शब्देन विनिर्दिशन्ति शैवायमीशं शिव ोचन् यम् वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्धजैनाः सत् श्री अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्या यम् प्रार्थयन्ते जगदीशितारम् स एक एव प्रभुरद्वितीयः ॐ तत्सत्